श्रीयमाष्टकम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा, धर्मं सूर्यः सुतं प्राप, धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः, अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं, कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे, नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम्, अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः, जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्, पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा, यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने, यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत्, यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः, यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा, धर्मं सूर्यः सुतं प्राप, धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः, अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं, कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे, नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम्, अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः, जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत्, पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा, यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने, यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत्,
यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनमिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदोयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनमिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदोयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री
प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्।
यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्।
स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम् तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम् येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी सञ्जितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम् तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम् येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च
तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे
नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम् तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समना मिति तं प्रणमाम्यहम् येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम् बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम् तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम् स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम् यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम् इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम् तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम् समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समना मिति तं प्रणमाम्यहम् येनातश्च कृतो विश्वे सर्वेषां जीविनां परं
कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः अतो यन्नाम समनामिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदूयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात्तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्। तपसा धर्ममाराध्य पुष्करे भास्करः पुरा धर्मं सूर्यः सुतं प्राप धर्मराजं नमाम्यहम्। समता सर्वभूतेषु यस्य सर्वस्य साक्षिणः
अतो यन्नाम समनमिति तं प्रणमाम्यहम्। येनातश्च कृतो विश्वे सर्वेषां जीविनां परं कामानुरूपं कालेन तं कृतान्तं नमाम्यहम्। बिभर्ति दण्डं दण्डाय पापिनां शुद्धिहेतवे नमामि तं दण्डधरं यः शास्ता सर्वजीविनां। विश्वं च कलयत्येव यः सर्वेषु च सन्ततम् अतीव दुर्निवार्यं च तं कालं प्रणमाम्यहम्। तपस्वी ब्रह्मनिष्ठो यः संयमी संजितेन्द्रियः जीवानां कर्मफलदस्तं यमं प्रणमाम्यहम्। स्वात्मा रामश्च सर्वज्ञो मित्रं पुण्यकृतां भवेत् पापिनां क्लेशदोयस्तं पुण्यमित्रं नमाम्यहम्। यज्जन्म ब्राह्मणोषेण ज्वलन्तं ब्रह्म तेजसा यो ध्यायति परं ब्रह्म तमीशं प्रणमाम्यहम्। इत्युक्त्वा सा च सावित्री प्रणनामयमं मुने यमस्त्वां शक्तिभजनं कर्मपाकमुवाचः। इदं यमष्टकं नित्यं प्रातरुत्थाय यः पठेत् यस्मात् तस्य भयं नास्ति सर्वपापात् प्रमुच्यते। महापापी यदि पठे नित्यं भक्तिसमन्वितः यमः करोति संशुद्धं कायव्यूहेन निश्चितम्।